नमस्कारः। सुप्रभातम्। अद्यतनी वार्ताः। होली उत्सवस्य समये 6 वर्षीयस्य बालकस्य मृत्युः। झारखण्डराज्यात् होलीदिने दुःखदवार्ता आगच्छति। होली उत्सवस्य समये एकस्य परिवारस्य उपरि शोकपर्वतः भग्नः अस्ति। होली उत्सवस्य समये अत्र एकस्य बालकस्य उपरि सङ्गीतपेटी पतिता, येन बालकस्य दुःखदः मृत्युः अभवत्। अस्याः घटनायाः अनन्तरं सम्पूर्णप्रदेशे शोकः भवति स्म। विरजापञ्जिका पाठम् अभवत्। ह्यः होली उत्सवे ओडिशाप्रदेशस्य माता विरजायाः क्षेत्रे होली उत्सवस्य पालनम् अभवत्। अस्मिन् अवसरे नूतनविरजापञ्जिकायाः पाठम् अभवत्, यतोहि ओडिशाप्रदेशस्य विरजापञ्जिकायाः प्रयोगः अधिकं भवति। अस्याः पञ्जिकायाः कार्यकारी विशुभसङ्क्रान्तौ भविष्यति। नासा अनुसन्धानकेन्द्रे ओडिया बालिका ईप्सिता। राज्यस्य कृते शुभसमाचारः अस्ति। अमेरिकी अन्तरिक्ष अनुसन्धानकेन्द्रे शोधं कर्तुं बालिकायाः चयनं कृतम् अस्ति। कटकमण्डलस्य तिखिरियाखण्डस्य नुआपटना ग्रामस्य ईप्सिता राज्याय एतत् सौभाग्यम् आनयति। ईप्सिता सम्प्रति नवी मुम्बई नगरस्य भारतीय भूचुम्बकत्व संस्थायाः तृतीयवर्षस्य वरिष्ठशोधसहकारिणी अस्ति। काकटपुरे मङ्गलवासरे मङ्गलामातुः पीठः चलचञ्चलः। ह्यः चैत्रमासस्य प्रथमः मङ्गलवासरः आसीत्। पुरीजिल्लायाः काकटपुरे मङ्गलमातुः पीठे जनानां समागमः दृश्यते। अस्मिन् अवसरे प्रथमदिने यात्रायाः मातुः सुप्रसिद्धस्य नेत्र उत्सवस्य आयोजनं भविष्यति इति सूचना अस्ति। अस्मिन् दिने मातुः मङ्गलायाः पूर्णतया प्राचीनदीतः आविर्भावः अभवत्। मातुः मन्दिरस्य च प्रतिष्ठा अभवत्। भारतेन सह वार्तालापं करोतु पूर्वराष्ट्रपतिः मालदीपः। चीन समर्थकस्य मालदीपीय राष्ट्रपतेः मोहम्मद मोइजु इत्यस्य भारतविरोधी वृत्तेः कारणात् अधुना देशस्य स्थितिः क्षीणा भवति। मालदीपे ऋणभारः वर्धमानः अस्ति, तस्मात् देशस्य रक्षणार्थं पर्याप्ताः उपायाः कर्तुं न शक्यन्ते। एतादृशौ परिस्थितौ मालदीपस्य पूर्वराष्ट्रपति इब्राहिम मुहम्मद सालिहः अवदत् यत् मोइजु स्वस्य हठवृत्तिं त्यक्त्वा समीपस्थैः देशैः सह मिलित्वा स्वदेशस्य आर्थिकसमस्यानां समाधानं कुर्यात्। होली उत्सवे विदेशी अभिनन्दनम्। भारतस्य महान् उत्सवेषु रङ्गानाम् उत्सवः होली अन्यतमः। भारतस्य विविधेषु उत्सवेषु विदेशात् अभिनन्दनानि आगच्छन्ति। सम्प्रति होलिका उत्सवे अपि विदेशात् अभिनन्दनम् आगतवान्। पाकिस्तानदेशस्य राष्ट्रपतिः जरदारी एवं प्रधानमन्त्री शहबाजः शरीफः वर्णनं पर्वणः होलिका उत्सवस्य शुभकामना दत्तवन्तौ। जुलै मासात् सेप्टेम्बर् मासपर्यन्तं प्रचण्डवृष्टिः भविष्यति। एशिया प्रशान्त आर्थिक सहकार जलवायु केन्द्रस्य पूर्वानुमानेन अस्मिन् वर्षे जुलै सेप्टेम्बर् मासयोः मध्ये मौसुमी ऋतोः चरमसमये भारते अनुमानात् अधिका वर्षा भवितुं शक्नोति। जलवायुविज्ञानकेन्द्रेण भारतस्य अस्मिन् वर्षे मौसुमी जलवायोः प्रथमं पूर्वानुमानं प्रकाशितम्। भारतमहासागरे चीनदेशस्य चिन्ता वर्धिता। भारतमहासागरे चीनदेशस्य क्रियाकलापं दृष्ट्वा भारतेन महत् निर्णयं गृहीतं यत् नौसैनिकपतानां कृते विपदः उत्पद्यन्ते। भारतेन भारतमहासागरं परितः 11 जलजहाजाः नियोजिताः सन्ति। तेन भारतीयनौसेनायाः 35 युद्धपोतानि अपि नियोजिताः सन्ति। समुद्रीयक्षेत्रे 5 विमानानि अपि नियोजितानि सन्ति। इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।